अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। मुखचन्द्रकलङ्काभमृगनाभिविशेषका। वदनस्मर माङ्गल्य गृहतोरणचिल्लिका। वक्त्रलक्ष्मी परीवाह चलन्मीनाभलोचना। नवचम्पकपुष्पाभनासा दण्डविराजिता। ताराकान्तितिरस्कारिनासाभरणभासुरा। कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा। ताटङ्कयुगलीभूततपनोडुपमण्डला। पद्मरागशिलादर्श परिभाविकपोलभूः। नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा। शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वला। कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा। निजसल्लापमाधुर्यविनिर्भर्त्सितकच्छपी।